वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। संस्कृतं ये प्रशंसन्ति संस्कृतं स्वदेशं ये च शंसन्ति धन्यं जीवन्ति ते नराः। Good afternoon everyone. Today we are delighted to present a fun and light-hearted skit in Sanskrit. Our story revolves around a group of 7 friends who came together to plan their day. Our skit aims to highlight the beauty of Sanskrit language. We hope you enjoy it. Let's begin. नमोस्तु सर्वेभ्यः। अद्य किं प्रयोजनं? नमः। अहं चिन्तयामि किं कर्तव्यं, किञ्चित् विश्रामः करणीयः अस्ति। आम्, अहम् अपि किञ्चित् मनोरञ्जनम् अपेक्षते। यदा महाविद्यालयात् अवकाशः प्रापिष्यामः तदा क्रीडा आयोजनं कुर्मः। क्रीडायाः प्रकारः कः? क्रिकेटं क्रीडितुम् उत्सुकः अस्मि। क्रिकेटं क्रीडितुम् उत्तमं। तर्हि क्रिकेटं क्रीडायां, किन्तु सर्वे एकस्मिन् स्थले एव योजयेम। किं समयः निश्चितः? अस्मिन् सायङ्काले 5:30 सर्वे सह तत्र क्रीडाया आरम्भं योजयेम। तर्हि क्रीडायोजनं सम्पूर्णम्। इदानीं कुत्र क्रीडायोजनम्? उद्यानं गच्छामः, तत्र क्रीडायै पर्याप्तं स्थानमस्ति। मम उद्यानं प्रियं स्थानमस्ति, तत्र क्रीडायाः उचितं स्थानमस्ति। क्रीडायाः समाप्ते सर्वे मिलित्वा विश्रामं कर्तुं योग्यमस्ति। अच्छा, योजनां निश्चितम् अस्ति। 5:30 उद्यानं क्रीडाया आरम्भे। सर्वे मित्राणि सह तत्र मनोरञ्जनम् अपि स्यात्। तर्हि योजना निश्चिता अस्ति। सर्वैः सह हर्षं कर्तुं सज्जाः वयम्। अरे मित्राणि, समयः समीपः, चलतु क्रीडायै। सर्वे सह क्रीडित्वा अस्माकं दिवसम् अविस्मरणीयं भविष्यति। चलतु, आद्यदिनं विशेषं भविष्यति। धन्यवाद सर्वेभ्यः। आद्यदिनस्य स्मृतिः सदैव अस्माकं हृदये भविष्यति। मित्राणि, एषा कथायाः समाप्तिः। यः दर्शकः सर्वेभ्यः सह समयं यापितवन्तः, अतः बहु धन्यवादः। आशामः यः कथायाः आनन्दम् अनुभवितवन्तः। यदि त्रुटयः अभवन् कृपया क्षम्यताम्। धन्यवादः। पुनः मिलने। सर्वेभ्यः शुभदिनं। धन्यवादः।